ॐ गं गणपतये नमः। श्री विघ्नेश्वर अष्टोत्तर शतनाम स्तोत्रम्। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो अव्ययः पूतो दक्षो अध्यक्षो द्विजप्रियः अग्निगर्भचिदिन्द्रश्रीप्रदो वाणीप्रदो अव्ययः सर्वसिद्धिप्रदर्शर्वतनयः शर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवो अनेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुर्शक्तिसंयुतः लम्बोदरशूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृती द्विजप्रियो वीतभयो गदी चक्रेक्षु चापधृत् श्रीदोजोत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नागराजयज्ञोपवीतवान् स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डो अग्रणीर्धीरो वागीशसिद्धिदायकः दूर्वाबिल्वप्रियो अव्यक्तमूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुर्जोत्सङ्गखेलनोत्सुकमानसः स्वलावण्यसुधासारो जितमन्मदविग्रहः समस्तजगदाधारो मायी मूषकवाहनः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दूर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् अवाप्नोति सर्वविघ्नैः प्रमुच्यते। ॐ गं गणपतये नमः।